सहस्राणि सहस्रतो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वदन्वानि तन्वसे अस्मिन् महत्यर्णवेऽन्तरिक्षे बवा अधि नीलग्रीवा श्रुतिकण्ठाः सर्वा अतः क्षमाचराः नीलग्रीवा श्रुतिकण्ठा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्चरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकासः कपर्धिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पतिरक्षय ऐलवृदायव्युदः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः य एतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्धसोधि तीर्धसोद्भास्तेभ्यो नमस्ते नो मृडयन्तु तेयम् विष्णो यस्य नोद्वेष्टितम् भोजम् वेदधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रौ अग्नौ यो अप्सु य ओषधेषु यो रुद्रौ विश्वा भुवना विवेश्य तस्मै रुद्राय नमो अस्तु एते सहस्रमयुतम् पाशा मृत्यो मर्त्याय हन्तवे तान्यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टु हि यस्विषुं सुधन्वा यो विश्वस्य क्षयति देशयस्य यक्ष्मा महेशौ मनसाय रुद्रम् नमो बिर्ध्येवमसुरम् दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वमेशजो यगुं शिवाभिमर्शनः ॐ शान्ति शान्ति शान्ति।